जय भोलेनाथ। आप सभी को नए वर्ष की हार्दिक शुभकामनाएं। 1 जनवरी 2026 पिता परमेश्वर ओम नमः शिवाय। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। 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 ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्
उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव वन्दनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्युमोक्षीमामृतात्। ओम नमः शिवाय।